संस्मरेन् नित्यं वेदवाणी प्रवर्तये। ओम श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेदपुरुषाय नमः, श्री गुरुचरणकमलेभ्यो नमः। हरिः ओम आनो भद्राः क्रतावो चान्तो पिसवातो दपधासो अपरीतास उद्भिदाः देवानो चाथा सदामितप्रेधे असन्नप्रायुव रक्षितारो दिवे दिवे बदराङ्कारणेभिः श्रेणोयामदेव बदरां पश्येमाक्षभिर्चादतराः स्थिरैराङ्गैस्तुष्टुवाग्भूतस्तानोभिर्चासेमाहि देवायितान् जादायुः स्वसति न इन्द्रो वृद्धसरवाः स्वसति नः पूषा वेदाः स्वसति न सतारक्षो अरिष्टनेमिः स्वसति नो बृहस्पतिर्दधातु। ओम शान्तिः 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 सुशान्तिर्भवतु सर्वाभीष्टशान्तिर्भवतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।